अथ षट्त्रिंशत्सर्गः इत्युक्तस्तारया वाक्यम् प्रश्रितम् धर्मसंहितम् मृदुस्वभावा सौमित्रिः प्रतिजग्राह तद्वचः तस्मिन् प्रतिगृहीते तु वाक्ये हरिगणेश्वर लक्ष्मणात् सुमहत्रासम् वस्त्रम् क्लिन्नमिवात्यजत् ततः कण्ठगतम् माल्यम् चित्रम् बहुगुणम् महत् चिच्छेदभिमदश्चासीत् सुग्रीवो वानरेश्वरः स लक्ष्मणम् भीमबलम् सर्ववानरसत्तमः अब्रवीत् प्रश्रितम् वाक्यम् सुग्रीवः सम्प्रहर्षयन् प्रणष्टाश्रीश्च कीर्तिश्च कपिराज्यम् च शाश्वतम् रामप्रसादात् सौमित्रे पुनश्चाप्तमिदम् मया कः शक्तस्तस्य देवस्य ख्यातस्य स्वेन कर्मणा तादृशम् प्रतिकुर्वीत अंशेनापि नृपात्मज सीताम् प्राप्स्यति धर्मात्मा बधिष्यति च रावणम् सहायमात्रेण मया राघवः स्वेन तेजसा सहायकृत्यम् किम् तस्य येन सप्तमहाद्रुमाः गिरिश्च वसुधा चैव बाणेनैकेन दारिताः धनुर्विस्फारमाणस्य यस्य शब्देन लक्ष्मण सशैलाकम्पिता भूमिः सहायैः किम् नु तस्य वै अनुयात्राम् नरेन्द्रस्य करिष्येऽहम् नरर्षव गच्छतो रावणम् हन्तुम् वैरिणम् सपुरःसरम् यदि किञ्चिदतिक्रान्तम् विश्वासात् प्रणयेन वा प्रेष्यस्य क्षमितव्यम् मे न कश्चिन्नापराध्यति इति तस्य ब्रुवाणस्य सुग्रीवस्य महात्मना अभवल्लक्ष्मणः प्रीतः प्रेम्णा चेदमुवाचः सर्वथा हि मम भ्राता सनाथो वानरेश्वर त्वया नाथेन सुग्रीव प्रश्रितेन विशेषतः यस्ते प्रभावः सुग्रीव यच्च ते शौचमीदृशम् अर्हस्त्वम् कपिराज्यस्य श्रियम् भोक्तुमनुत्तमाम् सहायेन च सुग्रीव त्वया रामः प्रतापवान् बधिष्यति रणे शत्रून् चिरान्नात्र संशयः धर्मज्ञस्य कृतज्ञस्य सङ्ग्रामेष्वनुवर्तिनः उपपन्नम् च युक्तम् च सुग्रीव तव भाषितम् दोषज्ञः सति सामर्थ्ये कोऽन्यो भाषितुमर्हति वर्जयित्वा मम ज्येष्ठम् त्वाम् च वानरसत्तमः दोषज्ञः सति सामर्थ्ये कोऽन्यो भाषितुमर्हति वर्जयित्वा मम ज्येष्ठम् त्वाम् च वानरसत्तम सदृशश्चासि रामेण विक्रमेण बलेन च सहायो दैवतैर्दत्त चिराय हरिपुङ्गव किन्तु शीघ्रमितो वीर निष्क्रमत्वम् मया सह सान्त्वयस्वभयस्यम् च भार्याहरणदुःखितम् यच्च शोकाभिभूतस्य श्रुत्वा रामस्य भाषितम् मया त्वम् परुषाण्युक्त स्तत्क्षमस्व सखे मम इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये किष्किन्धाकाण्डे
षट्त्रिंशत् सर्गः।